कात्यायनाय विद्महे कन्याकुमारी धीमहि दुर्गे प्रचोदयात् नमो देव्ये महादेव्ये शिवायै सततं नमः नमः प्रवृत्ये भद्रायै नियताः प्रणताः दुर्गे स्मृता हरसि भीतिमशेषदन्तोः स्वस्थे स्मृता मदिमदेव शुभां ददासि दारिद्र्ये दुःखमयहारणिकात्मजन्या सर्वोपकारकरणाय सदार्द्रचित्ता या श्री स्वयं सुकृतिनां भवनेश्वरलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धासितां कुलजनप्रभवस्य नत्या तां तां निजास्तपरिपालय देवि विश्वं तामग्निवर्णां तपसात्मलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिर्द दुर्गाणि विश्वाः पोष्टवृत्वे बहुलानुर्वे भवातो गायतनयाययो विश्वाणि नो दुर्गः जातवेदस्यं धुन्ननावा दुरितातिपरिषे त्रिवन्मनसा कृतानो स्माकं बोध्यमिता कृतनाजिदगो सहमानमुग्रमग्निगोः वेम परमात् ततस्थात् पर्वशतदुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यक्तिः रत्नोषिकमेट्योद्धरेषु सनाच्च होत नव्यश्च दत्सि साञ्जाग्ने धर्मं विप्रयस्वास्वभ्यं जतो भगमाजरस्वा कृष्णमयजो निषक्तं तवेन्द्र विष्णु रणुशङ्करेम नागस्य पृष्ठमभिसंवसानो वैष्णवेन् लोके हमादयन्ता